पूजायां सङ्कर्षणमन्त्रेण लाजम्। ॐ नमो भगवते सङ्कर्षणाय स्वाहा। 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 स्फुलिङ्गिन्यां प्रद्युम्नमन्त्रेण तिलम्। ॐ नमो भगवते प्रद्युम्नाय स्वाहा। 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 विश्वरूपायां अनिरुद्धमन्त्रेण मुखम्। ॐ नमो भगवते अनिरुद्धाय स्वाहा। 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 करालिकायां कुङ्कुमेन मधुचा। ॐ सहस्रशीर्षा पुरुषः सहस्राक्ष सहस्रपात् समोगं विश्वतो कृत्वा अत्यरिष्टुदिशाकुलति स्वाहा। ततः अग्निजटाचालयाधारादिपद्मान्तं योगपीठं परिकल्प्य ॐ आधारशक्त्यै स्वाहा। ॐ पूर्णकालाग्न्यै स्वाहा। ॐ अनन्ताय स्वाहा। ॐ धरण्यै स्वाहा। ॐ धर्माय स्वाहा। ॐ ज्ञानाय स्वाहा। ॐ भैरवाय स्वाहा। ॐ ऐश्वर्याय स्वाहा। ॐ सदाशिवाय स्वाहा। ॐ ऋग्वेदाय स्वाहा। ॐ यजुर्वेदाय स्वाहा। ॐ सामवेदाय स्वाहा। ॐ अथर्ववेदाय स्वाहा। तन्मोदिकाङ्गाराय स्वाहा। युक्तेशसाङ्गाराय स्वाहा। वैकारिकाङ्गाराय स्वाहा। सत्त्वगुणाय स्वाहा। रजोगुणाय स्वाहा। तमोगुणाय स्वाहा। महेन्द्रजव्यवात्मपद्म स्वाहा। आसुररूपाय जीवात्मने स्वाहा। रामण्यमण्डलाय स्वाहा। साक्षमण्डलाय स्वाहा। आं सूर्यमण्डलाय स्वाहा। ॐ पद्माय स्वाहा। तं ब्रह्मणे स्वाहा। ॐ विष्णवे स्वाहा। ॐ सनत्कुमाराय स्वाहा। ॐ सनकाय स्वाहा। सनन्दनाय स्वाहा। ॐ दुर्गाय स्वाहा। विघ्नेशाय स्वाहा। नारदाय स्वाहा। अस्मत्गुरुभ्यो नमः स्वाहा। अस्मत्परमगुरुभ्यो नमः स्वाहा। अस्मत्परमेश्वरुभ्यो नमः स्वाहा। अस्मत्सर्वगुरुभ्यो नमः स्वाहा। योगपीठादिदेवताभ्यो नमः। गन्धमलिङ्गराय स्वाहा। पुष्पलिङ्गराय स्वाहा। धूपलिङ्गराय स्वाहा। दीपलिङ्गराय स्वाहा। ततः अग्निमध्यस्य योगासनाष्टाक्षरविद्यया आगच्छ पदयुक्तेन तेजोरूपं पिङ्गलनाट्यक्षरमार्गतः वेदकेन वायुना तेज्य प्रतिष्ठं विभाव्य तत्पीठस्थमूलपिण्डदानकृते साकारं ध्यात्वा मन्त्रन्यासं कुर्यात्।